श्रीदुर्गा त्रिजगन्माता श्रीमत्कैलासवासिनी। हिमाचल गुहा कान्तमाणिक्य मणिमण्डपा। गिरिदुर्गा गौरहस्ता गणनाथ वृताङ्गणा। कल्पकारण्य संवीत मालती कुञ्ज मन्दिरा। धर्म सिंहासनारूढा डाकिन्यादि समाश्रिता। शुद्ध विद्याधरा मत्स्यवधूटी निकरस्तुता। चिन्तामणिशिला क्लृप्त द्वारावळि गृहान्तरा। कटाक्ष वीक्षणापेक्ष कमलाक्षि सुराङ्गना। लीला भाषण संलोल कमलासन वल्लभा। यामळोपनिषन्मन्त्र विलपच्छुक पुङ्गवा। दूर्वादळ श्यामरूपा दुर्वारमदविह्वला। नवकोरक सम्पच्छ्री कल्पकारण्यकुन्तला। वेणी कैतक बर्हांशु विजित स्मर पट्टसा। कच सीमन्त रेखान्त माणिक्यलम्बिका। पुष्पबाणशरालीढ घन धम्मिल्लभूषणा। फालचन्द्रकला प्रान्त सत्सुधा बिन्दुमौक्तिका। चूलिकादम्बिनी श्लिष्ट चन्द्ररेखाललाटिका। चन्द्रमण्डल संयुक्त भौम कुङ्कुमरेखिका। केशाभ्रमुक्त कोदण्ड सदृग्भ्रूलतिकाञ्चिता। मारचापल सच्छुभ्र मृगनाभिविशेषका। कर्णपूरित कल्हार काक्षितापाङ्गवीक्षणा। क्षीराशयोत्पलाकार विलसत्कृष्णतारका। नेत्रपङ्केरुहान्तस्थ भ्रमद्भ्रमरतारका। गरळावृत कल्लोल निमेषाञ्जन भासुरा। तीक्ष्णाग्रधारा प्रद्युम्न शस्त्र प्रत्यस्त्र वीक्षणा। मुखचन्द्र सुधा पूरलुठन्मीनाभलोचना। मौक्तिकावृत मण्डलद्वयमण्डिता। कन्दर्पध्वजताकीर्ण मकराङ्कित कुण्डला। कर्णरत्नौघ चिन्तार्क कमनीय मुखाम्बुजा। कारुण्यस्यन्दिवदना गण्डमूल सुकुङ्कुमा। ओष्ठबिम्ब फलामोद शुकतुण्डाभनासिका। तिलचम्पक पुष्पश्रीनासिकाभरणोज्ज्वला। नासा चम्पक संस्रस्त मधुबिन्दुकमौक्तिका। मुख पङ्कज किञ्जल्क मुक्ता जालसुनासिका। साणुवेष मुखास्वादलोलुपाधर पल्लवा। रदनांशु नटी रङ्ग प्रस्तावन पटाधरा। दन्तलक्ष्मी गृहद्वार नीहारांश्वधरच्छदा। विद्रुमाधर बालार्क मिश्र स्मेरांशु कौमुदी। मन्त्रबीजाङ्कुराकार द्विजावळि विराजिता। सल्लापलक्ष्मी माङ्गल्य मौक्तिकस्रग्रदालया। ताम्बूलसार सौगन्धि सकलाम्नाय तालुका। कर्णलक्ष्मी विलासार्थ मणिदर्पण गण्डभूः। कपोलमुकुटाक्रान्त कर्णताटङ्कदीधितिः। मुखपद्मरजस्तूल हरिद्राचूर्णमण्डिता। गण्डादर्श प्रभासान्द्र विजित श्रीविराजिता। देशिकेश हृदानन्द सम्पच्छुभुकपेटिका। शरभाधीश सम्बद्ध माङ्गल्यमणिकन्धरा। कस्तूरी पङ्क सञ्जात गळनाळमुखाम्बुजा। लावण्याम्भोधि मध्यस्थ शङ्ख सन्निभकन्धरा। गलशङ्खप्रसूतांशुमुक्तादामविराजिता। मालती मल्लिका तुल्यभुजद्वयमनोहरा। कनकाङ्गदकेयूरच्छविनिर्जित भास्करा। प्रकोष्ठवलयाक्रान्त परिवेश गृहद्युतिः। वलयद्वय वैडूर्य ज्वालालीढकराम्बुजा। बाहुद्वयलताग्रस्थ पल्लवाभकराङ्गुलिः। करपङ्केरुहभ्राम्य द्रविमण्डल कङ्कणा। अङ्गुली विद्रुमलता पर्व स्वर्णाङ्गुलीयका। भाग्यप्रदकरान्तस्थ शङ्ख चक्राङ्कमुद्रिका। करपद्मदळ प्रान्त भास्वद्रत्न नखाङ्कुरा। रत्नग्रैवेयहारादिरमणीय कुचान्तरा। प्रालम्बिकौस्तुभमणि प्रमालिप्तस्तनान्तरा। शरभाधीश नेत्रांशु कञ्चुकस्तनमण्डला। रति विवाह काल श्री पूर्णकुम्भस्तनद्वया। अनङ्ग जीवन प्राण मन्त्र कुम्भस्तनद्वया। मध्यवल्ली प्राज्यफलद्वय वक्षोज भासुरा। स्तन पर्वत पर्यन्त चित्र कुङ्कुम पत्रिका। भ्रामरालीढराजीव कुड्मलस्तन चूचुका। महाशरभ हृद्राग रक्त वस्त्रोत्तरीयका। अनौपम्याति लावण्य पार्ष्णिभागाभिनन्दिता। स्तनस्तबकरा राजद्रोमवल्ली दळोदरा। कृष्णा रोमावळी कृष्ण सप्तपत्रोदरच्छविः। सौन्दर्यपूर सम्पूर्ण प्रवाहावर्तनाभिका। अनङ्गरसपूराब्धितरङ्गा भवलित्रया। सन्ध्यारुणांशु कौसुम्भ पटाव्रतकटीतटी। सप्त किङ्किणिका चिञ्चद्रत्नकान्तिकलापिनी। मेखलादाम सङ्कीर्ण मयूखावृतनीविका। सुवर्ण सूत्रा कलित सूक्ष्म रत्नाम्बराचला। वीरेश्वरानङ्ग सरित्पुलिनी जघनस्थला। असादृश्य नितम्ब श्रीरम्य रम्भोरुकाण्डयुक्। हलमल्लक नेत्रा भव्याप्त सन्धि मनोहरा। जानुमण्डलधिक्कारि राशिकूटतटीकटी। स्मरतूणीर सङ्काश जङ्घाद्वितय सुन्दरी। गुल्फद्वितय सौभाग्य जिततालफलद्वये। द्विमणिर्मज्जलाभाङ्घ्रियुग्मनूपुरमण्डला। रणद्वलय सल्लापद्रत्नमालाभपादुका। प्रमदात्मक शस्त्रौघ विलसद्धर्म पुस्तका। आधार कूर्म पृष्ठाभ पाद पृष्ठ विराजिता। पादाङ्गुलि प्रभाजाल पराजित दिवाकरा। चक्र चामर मत्स्याङ्क चरणस्थल पङ्कजा। सुरेन्द्र कोटि मकुटी रत्न सङ्क्रान्त पादुका। अव्याज करुणा गुप्त तनुरव्याज सुन्दरी। शृङ्गार रस साम्राज्य पद पट्टाभिषेचिता। शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला। उमा कात्यायनी भद्रा पार्वती पावनाकृतिः। मृडानी चण्डिका माता रतिर्मङ्गलदेवता। काली हैमवती वीरा कपाली शूलधारिणी। शरभा शाम्भवी माया तन्त्रा तन्त्रार्थरूपिणी। तरुणा धर्मदा धर्मा तापसी तारकाकृतिः। हरा महेश्वरी मुग्धा हंसिनी हंसवाहना। भाग्या बलकरी नित्या भक्तिगम्या भयापहा। मातङ्गी रसिका मत्ता मालिनी माल्यधारिणी। मोहिनी मुदिता कृष्णा मुक्तिदा मोदहर्षिता। शृङ्गारी श्रीकरी शूरा जयिनी जय शृङ्खला। सती तारात्मिका तन्वी तारनादा तटित्प्रभा। अपर्णा विजया नीली रजिता त्वपराजिता। शङ्करी रमणी रामा शैलेन्द्रतनया मही। बाला सरस्वती लक्ष्मीः परमा परदेवता। गायत्री रसिका विद्या गङ्गा गम्भीरवैभवा। देवी दाक्षायणी दक्षा दमनी दारुणप्रभा। मारी मारकरी मृष्टा मन्त्रिणी मन्त्रविग्रहा। ज्वाला।